नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चायुक्तस्य भावना न चायुक्तस्य भावना न चायुक्तस्य भावना नास्ति बुद्धिरयुक्तस्य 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 न चायुक्तस्य भावना न चाभावयतः शान्तिः न चाभावयतः शान्तिः न चाभावयतः शान्तिः न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् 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 न चाभावयतः शान्तिः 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 अशान्तस्य कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्।